उद्यद्भानुसहस्रकान्तिमरुणं क्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटिं विद्यामभीतिं वरम् हस्ताब्जर्दधतिं त्रिनेत्रविलसाद् वक्त्रारविन्दश्रियं देवीं बद्धहिमांशुरत्नमुकुटां वन्दे रविन्दस्थितां वन्दे रविन्दस्थितां नमो नमः। अद्य भवितव्यता, यतो हि भवितव्यानां द्वाराणि भवन्ति सर्वत्र। परमात्मनः इच्छा बलीयसी। अधुना एनं विषयम् अवलम्ब्य किञ्चित् विवक्षुः अस्मि। भवितव्या अवश्यं भवत्येव, तस्याः भवितव्यतायाः प्रतिकारं कर्तुं वयं न शक्नुमः। यदि भवितव्यतायाः प्रतिकारं वयं कर्तुं शक्नुमः तदा स्वाभाविकतया सर्वेपि जीवाः मानवाः तां भवितव्यतां सुखानुभूतिपूर्वाम् एव इच्छन्ति, दुःखानुभूतिपूर्विकां न इच्छन्ति इति स्वाभाविकम्। किन्तु भवितव्यानां द्वाराणि सर्वत्र भवन्ति, कालिदासस्योक्तिः। अत एव केनचित् कविना लिखितमस्ति, अवश्यं भाविनो भावा भवन्ति महतामपि अवश्यं भाविनो भावा भवन्ति महता। महतां जीवनेपि भाविनः भावाः ये सन्ति ते अवश्यं भवन्त्येव। नग्नत्वं नीलकण्ठस्य महाहीशयनं हरे। उदाहरणेन सिद्धान्तस्य पुष्टिर्भवति। तथा तु अत्र परमात्मा तु निज इच्छा निर्मिततनुः, किन्तु भावाः भवन्ति एतत् प्रदर्शनाय सिद्धान्तपुष्टिहेतवे उदाहरणत्वेन अत्र कविना नीलकण्ठस्य नग्नत्वं हरेः महाहि शयनम् एतत् अत्र प्रदत्तम्। इतोप्यधिकं किं ब्रूमः, अवश्यं भाविनो भावा भवन्ति महतामपि, यदि न भवन्ति चेत् तदा दुःखेर्न लिप्तेरन् नलरामयुधिष्ठिराः। अतः भाविनः भावः भवन्ति। यदि जीवने वयं चिन्तयामः इति भावः किमर्थं भवन्ति, तर्हि
ते अवश्यं भवन्ति तदर्थं यतो हि भवितव्यता भवितव्यतायाः विषये वयं किमपि चिन्तयामः किन्तु भवितव्यता भवत्येव खलु पुनरपि एकम् उदाहरणं श्लोकमाध्यमेन चिन्तयामः स्वयं महेशः स्वशुरो नगेशः स्वयं महेशः श्वशुरो नगेशः सखा धनेश तनयो गणेश सखा धनेश तनयो गणेश भगवान महेश्वरः स्वयं महेशः स्वसुरः नगेशः हिमालयः सखा धनेशः कुबेरः तनयः विघ्नाधिपतिः सिद्धबुद्धिप्रदः भगवान् आहुवाहनः गणेश्वरः तथापि भिक्षाटनमेव शम्भो तथापि भिक्षाटनमेव शम्भो बलीयसि केवलमीश्वरेच्छा अवश्यं भाविनः भावाः भवन्ति तथापि भिक्षाटनमेव शम्भोः किमर्थम् इत्युक्ते चेत् भवितव्यता ईश्वरेच्छा एव बली अस्ति अतः एतत् भवत्येव सुरक्षितेपि यदि भवितव्यतायाम् अथवा यदि भवितव्यता प्रतिकूला चेत् सुरक्षितस्यापि नाशः भवति अरक्षितमपि यदि भवितव्यता अनुकूलता चेत् तस्य संरक्षणं भवति यथा अरक्षितं तिष्ठति नैव रक्षितं सुरक्षितं दैवहतं विनश्यति अरक्षितं तिष्ठति नैव रक्षितं सुरक्षितं दैवहतं विनश्यति जीवत्यनाथोऽपि वने विसर्जितः जीवत्यनाथोऽपि वने विसर्जितः अनाथः असुरक्षितः वने विसर्जितः अपि जीवति कृतप्रयत्नोऽपि गृहे न जीवति कृतप्रयत्नोऽपि गृहे न जीवति यतो हि भवितव्यता भवितव्यतायाः विषये इतोप्यधिकं किं ब्रूमः किन्तु पुरुषः पौरुषं तावद् यावद् दैवं तु सन्मुखं यावत् दैवं सन्मुखं यावत् भाग्यस्य सामुख्यं तदा चिन्ता नास्ति किन्तु विपरीतगते दैवे न च पुरुषो न च पौरुषं कारणं प्रतिकूलता भवितव्यतायां तन्नास्ति इति न भवितव्यता एव भवति अत एव तु तत्र प्रवेशावसरे स्फुरति च बाहुः कुतः फलमिहास्य तत्र कविः कालिदासः कथयति भवितव्यानां द्वाराणि भवन्ति सर्वत्र अतः प्रतिकूलतायाः
वा अनुकूलतायाः विषये यदि वयं चिन्तयामः चेत् तदा एतत् स्वाभाविकतया ज्ञातुं शक्यते यत् भवितव्यता एव प्रधाना अस्ति. भवितव्यतायाः कारणेन एव आनुकूल्यता प्रतिकूल्यता एतत् सर्वमपि भवति. अनुकूलता प्रतिकूलता कारणेन एव मानवः शक्तिमान् वा शक्तिरहितः प्रधानीभूतः अथवा अप्रधानः एतत् सर्वमपि मानवस्य जीवने तदा द्रष्टुं शक्नुमः यदा तस्य एतदेव यत् भवितव्यता कीदृशी इति. अतः भवितव्यतायाः विषये अत्र प्रतिपादितम् अस्तु तावत्.